नमस्कारं स्वामी। नमस्कार। कृशाणुः यद्यपि विद्यते कामाक्ष्याः सर्वाभिनन्दनीयं सौन्दर्यं तथापि मुधा तदिति प्रतिभाति। पश्यन्तु, ह्यः अस्माभिः कामाक्षी देवी वर्णनम् आरब्धम्। तत्र कृशाणुः वदति, यद्यपि कामाक्ष्या त्वया यद्यद् वर्णितं तत्सर्वं प्रशंसा योग्यम् अस्ति, सौन्दर्यं वर्तते, तथापि तत्सर्वं व्यर्थम् इव प्रतिभाति इति वदति। तर्हि व्यर्थम् इव प्रतिभाति इत्यत्र किं कारणम् इति चेत् वदति, कान्तो विरूपाक्ष इति प्रतीतः कामस्य हन्ता गिरिराजपुत्र्याः स्तम्भे रमास्य स्तनयोऽपि तस्याः लम्बोदरः किम्बलमाह विरूप्यम्। स्वामी, अयं तत्र भवद्भिः केन प्रकारेण वर्णितः एतादृशरूपेण यस्याः कामाक्ष्याः वर्णनं कृतं सा कीदृशी इति चेत् गिरिराजपुत्र्याः। गिरिराजः कः? हिमालयः। हिमालयस्य पुत्री का? पार्वती कामाक्षी। गिरिराजपुत्र्याः कान्तः नाम पतिः कः? विरूपाक्षः। विरूपे अक्षिणी यस्य सः विरूपाक्षः। विरूपं नाम कुरूपं, कुत्सितं रूपं, नाम त्रिनेत्रधारी इति शिवस्य नाम अस्ति। अतः कुरूप विरूपाक्षः। अनन्तरं किं कृतवान्? कामस्य हन्ता, धर्म अर्थ काम इति तृतीय पुरुषार्थभूतस्य कामस्य हन्ता। कामस्य हन्त्या इत्यत्र मन्मथस्य हन्ता इत्यपि अर्थः। अनन्तरं तस्याः पार्वत्याः तनयः कः? स्तम्भे रमास्य तनयोऽपि। तनयः अपि स्तम्भे रमास्यः। स्तम्भे रमा इत्युक्ते गजः इत्यर्थः, नूतनः शब्दः। स्तम्भे रमाः इत्युक्ते गजः, गजमुखः। तस्याः तनयकः स्तम्भे रमास्य। अनन्तरं लम्बोदरः। लम्बोदरः इत्युक्ते बृहदुदरवान्। किं फलाभिरूप्यं? पश्यतु, पतिः विरूपाक्षः, पुत्रः गजाननः, तस्य उदरं तावत् लम्बोदरत्वेन वर्तते। तादृश पुत्र पतियुक्तायाः तत्र गिरिराजपुत्र्याः वैभवम् एतमस्ति। भवान् किं कथं तस्याः सौन्दर्यं वर्णयति इति पृच्छति। श्लोकार्थः अवगतो वा? அது பார்வதியினுடைய கணவன் விரூபாக்ஷன், 3 கண்களை உடையவன், மன்மதனை கொண்டவன். அவனுடைய பிள்ளை யாருன்னா யானை முகன், பெரிய வயரை உடையவன். அவருடைய உருவம் எப்படி இருக்கும்? ஆபிரூபியம் கிம் பலம் குத்சித பலமேவ பவதி इत्यर्थः। अत्र नूतनं पदम् अस्माभिः पूर्वं ज्ञातपूर्वमपि स्तम्भे रमः इति शब्दस्य गजः इत्यर्थः, गजमुखः, गजाननः। अत्र स्तम्भे रमः इति उच्यते। अनन्तरम् अनयोः खलु अंबिका त्र्यम्बकयोः दाम्पत्यम् अननुरूपमिति व्यक्तमेव। पश्यतु, अंबिका कामाक्षी देव्याः एवं त्र्यम्बकस्य शङ्करस्य तयोः दम्पत्योः दाम्पत्यम् अननुरूपम्, अनुरूपं नास्ति।
अनयोः दम्पत्यं कथमस्ति अननरूपं वर्तते समीचीनं नास्ति इति वर्णयति कथम् इत्युक्ते इयं हि सर्वमङ्गला सदुश्मशानमन्दिरो विभाति कैमवत्यसो ससाति दिक्षु भिक्षुकः यन्तु कुङ्कुमाङ्किता स भस्मराशिरूषितः हरालकुन्तला च सा जटाभिरेच भीषणः। अयं श्लोकः एवमेव पठनीयः। कथम् इयम् अम्बिका कथमस्ति सर्वमङ्गला सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते इति श्लोकः। इयम् अम्बिका कथमस्ति सर्वमङ्गला सर्वाणि मङ्गलानि यस्याः सा सर्वमङ्गला अस्ति। सः त्र्यम्बकः कथमस्ति श्मशानमन्दिरः श्मशानमेव श्मशानतुल्यं मन्दिरमस्ति। पश्यन्तु इयं हि सर्वमङ्गला सतु श्मशानमन्दिरः सदा श्मशानमेव श्मशानं नाम पितृवनमेव श्मशानतुल्यं मन्दिरमस्ति। अनन्तरं विभाति हैमवत्यसौ असौ हेम्ना स्वर्ण अलङ्कारादिभिः अलङ्कृता वर्तते कामाक्षी स याति दिक्षु भिक्षुकः सा किं करोति दिक्षु सर्वासु दिक्षु भिक्षां याचते। इयं तु कुङ्कुमाङ्किता इयं तावत् किं करोति कुङ्कुमेन कस्तूरिकादि सुगन्धैः परिमलिता वर्तते। भस्मराशिरूषितः सा किं कृतवान् श्मशाने विद्यमान भस्म समूहेन विलिप्तः वर्तते। एवं अरालकुन्तला च सा अरालकुन्तला अराला नाम कुटिलकेशयुक्ता वर्तते। अयं कथमस्ति सा जडाभिरेष भीषणः अयं तावत् जडाभिः तापसः इति तृतीय कारकप्रयोगः वर्तते। जडाधारणेन भयङ्करः वर्तते। एवं रूपेण तयोः पतिपत्नी भावः वर्तते इति कृशाणुः वर्णयति। अयं श्लोकः एवं वक्तव्यः इयं हि सर्वमङ्गला सतु श्मशानमन्दिरो विभाति हैमवत्यसौ स याति दिक्षु भिक्षुकः यन्तु कुङ्कुमाङ्किता स भस्मराशिरूषितस्तरालकुन्तला च सा जडाभिरेष भीषणः। शिव पार्वत्यों को दाम्पत्यं कथञ्चिदपि न सम्भवति नाम एवं कल्पना करोति अयं कविः। नाम पार्वती सर्वमङ्गला वर्तते अयं श्मशाने वसति एषा तावत् सुवर्ण आभरणैः भरिता वर्तते अयं भिक्षां करोति दिक्षु। इयं कुङ्कुमवर्णयुक्ता वर्तते स्वयं भस्मराजुभिः अलङ्कृतो वर्तते। अस्याः केशाः अतीव कुटिला कुन्तलतया वर्तते एषा तावत् जटाभिः भयङ्करो वर्तते इति अस्य श्लोकस्य अर्थः। अनन्तरश्लोकः विश्वासु वयस्य मैवं वादीः एवं मा वदतु कुतः न खलु अप्रशस्तिरप्यावासवासप्रभृतिभिः सांसिद्धिकम् अभिरूपाणाम् अभिरूप्यम् अपहीयते। पश्यन्तु अभिरूपाणां नाम अभिरूपाः इत्युक्ते ज्ञानिनः अभिरूपाणां वासस्थानभूतं वासः इत्युक्ते वस्त्रम् इत्यर्थः। तद् स्वभावसिद्धं वर्तते अभिरूपं सौन्दर्यं तत्र न नश्यति। केवलं रूपं दृष्ट्वा तेषां वस्त्रादिकं दृष्ट्वा तेषाम् अपहासं मा करोतु इति वर्णयति।
निवस्तां वा कृत्यं हिवसुतु चिरं वा पितृवने शिवस्तावद्धाम अहिनमथाप्येष सुभगः परीतं शैवालैः उषितमपि भङ्गेषु मलीनां बिभ्राणम् इमेह कमनीयं न कमलम्। अयं श्लोकः अत्यन्त रमणीयः। किम् इत्युक्ते शिवः किं करोति? कृत्तिम् इत्युक्ते गजस्य चर्म यद्भवति तद् वेष्टितवान् अस्ति। कः? शिवः तावत् कृत्तिं निवस्तां, नाम कृत्तिवासः इति नाम अस्ति शिवस्य। तत्र धार्यमाणः वर्तते शिवः। सः किं करोति? चिरं पितृवने निवसतु। चिरं नाम बहुकालं यावत् पितृवनं नाम श्मशाने सः वासं करोतु वा। एवम् अहिगणम् अहिः नाम सर्पः, सर्पाणां समूहः खड्गकुण्डलादिरूपेण धार्यमाणः अपि अस्ति। तथापि एषः सुभगः इत्युक्ते शोभन ऐश्वर्य दाता वर्तते। कुतः? पश्यन्तु, शिवः गजचर्मधारी, अनन्तरं सः बहुकालं पितृवने श्मशाने निवसति। स्वकण्ठे सर्पाणां कुण्डलादिरूपेण धारणं करोति। तथापि एषः शुभः शोभनं करोति, सुन्दरं। कुतः इत्युक्ते पश्यन्तु, कमलमस्ति, कमलं मलीनं पङ्केषु शैवालैः परीतं। शैवालः इत्युक्ते वयं जानीमः पाशी इत्युच्यते। शैवालैः परीतमस्ति। पङ्के उषितं, पङ्कः नाम शेर् इत्युच्यते। पङ्के तावत् विद्यमानम्। अनन्तरं मलीनाम् अली इत्युक्ते भ्रमराः। तत्र अलीनाम् इत्यत्र तत्र अलीनां तावत् किं करोति इत्युक्ते विभ्राणं किमनीयं न कमलम्। अतः मधुराणां कमनीयं सुन्दरं न किं नाम यः कमलपुष्पस्तावत् पङ्के उत्पन्नं समीपे शैवालैः परितं वर्तते। तथापि अस्माभिः शिरसि धार्यमाणमस्ति खलु। एतदेव कालिदासः किमिति कथयति, किमिह मधुराणां मण्डनं नाकृतीनाम्। अतः माधुर्यं वस्तुषु नास्ति, वस्तु धार्यमाण व्यक्तिषु अपि नास्ति। अस्माकं दृष्टौ एव, अस्माकं दर्शने एव दोषः वर्तते इति वर्णयति। श्लोकार्थः पुनः कथयामि। शिवन् ஞானத்தோலை உழுத்து கொண்டுதரா இருக்கட்டும், பகுகாலம் ஸ்மசானத்தில் வசிக்கட்டும், ஆனாலும் அவன் மங்களத்தை கொடுக்கக்கூடியவன். எவ்வாறு தாமரையானது சுற்றும் பாசியினால் சூழப்பட்டதாக இருந்தாலும், சேற்றிலே உண்டாக இருந்தாலும், நீல வர்ணத்துடன் அழுக்காக இருந்தாலும், பிரமரங்கள் வண்டுகள் அதிலே வந்து வசிக்கின்றன. அதே போன்று அது யாராவது ஏற்றுக்கொள்ளாமல் இருக்கிறார்களா? சார், எல்லாரும் தாமரை எவ்வாறு ஏற்றுக்கொள்கிறார்களோ அதே போன்று அப்படின்னு இந்த ஸ்லோகத்தை சொல்றான். ஸ்லோகத்துக்கு அர்த்தம் புரிஞ்சுதா? ஆம் சுவாமி. इदानीं रमणीय सखि पुरुषो रमणीयत्रैव रज्यति विदग्धा श्लोकः स एव सुभगः चित्तं सक्तं हि यत्र रसिकस्य इति शिवपार्वत्योः प्रेमातिशयं वर्णयति। शिवपार्वत्योः प्रेमातिशयं वर्णयति। कः अयं? किम् इत्युक्ते सही पुरुष सही रमणीयः अस्ति, सुन्दरः वर्तते। सः कः? यस्मिन् पुरुषे एव
रमणीया स्त्री रज्यते रमणीया स्त्री तावत् रमते एवं यत्र श्लोके रसिकस्य अलङ्कारादि साहित्यम् अस्ति इदानीम् अलङ्कारसहितं साहित्यग्रन्थो वर्तते चेत् तत्र रसिकस्य चित्तं तावत् संलग्नं भवति एक एव श्लोकः सुभगः वर्तते मनोहरं वर्तते इति अस्य श्लोकस्य अर्थः उदाहरणं सम्यक् यदि एकस्यैव श्लोकस्य रसिकः तावत् अलङ्कारात् साहित्यसम्पन्नं संलग्नं वर्तते प्रीतियुक्तः वर्तते तद्वत् अयमपि शिवः अत्यन्तं सुन्दरः तत्रैव सर्वे प्रीताः भवन्ति इति अस्य श्लोकस्य अर्थः एतावत् पर्यन्तं किम् उक्तम् इत्युक्ते शिवस्य पार्वत्याश्च यत् अत्यन्त आश्चर्यजनकं तद् वर्तते अवधार्यताम् अतिमात्रं चित्तं शिवाक्ष्यालोकितः कामो जित इत्येव शुश्रुम व्यत्यासोऽत्र जितो यस्मात् कामाक्ष्यालोकतः शिवः पश्यन्तु शिवाक्ष्यालोकितः शिवस्य अक्ष्णा नाम ललाटे विद्यमान तृतीय नेत्रेण दृष्टः न किं जातं कामः मन्मथः जितः इत्यर्थः एवं व्यत्यासो अत्र जितः वैपरीत्यं वर्तते कामस्य मदनस्य अक्ष्णो आलोकितः शिवः जितः नाम कामाक्षी देव्याः आलोकेन जितः इति मन्मथस्य स्वतृतीय नेत्रेण मन्मथस्य नाशनं कृतवान् भस्मीकरणं कृतवान् परन्तु यस्याः कामाक्ष्याः आलोकनेन कामस्य अक्ष्णः आलोकनेन तावत् शिवः पराजितः इति अयं श्लोकः शिवाक्ष्यालोकितः कामो जित इत्येव शुश्रुम व्यत्यासोऽत्र जितो यस्मात् कामाक्ष्यालोकतः शिवः अनन्तरं पुष्कलं किल एतावत्पर्यन्तं भवता यद्यदुक्तं तत्सर्वं मया समाधानं दत्तं परन्तु इदानीम् अन्तिमं वदामि पुष्कलं किल पुत्रभाग्यमपि पर्वतराजकन्यायाः पर्वतराजकन्या का अंबिका पुत्रभाग्यमपि पुष्कलमस्ति किं कुशलीभनाथ वक्त्रः पुत्रः प्रथमः हिमाद्रितनयायाः पञ्चास्यात् पितुरधिकः षडाननो नन्दो द्वितीयोऽस्याः पश्यतु हिमाद्रितनयायाः हिमाद्रितनया नाम हिमगिरितनये केमलते इति गानमपि वर्तते तादृश हिमाद्रितनयायाः पार्वत्याः भाः इत्युक्ते नक्षत्रऋक्षम्भं ताराः इति नक्षत्रमित्यर्थः नक्षत्राणां नाशः कः इत्युक्ते चन्द्रैव मुखम् इभनाथः इभः नाम गजः गजेन्द्रस्य मुखं कुशलीभनाथ वक्त्रः कल्याण गुणयुक्तः प्रथमपुत्रः गजाननः प्रथमपुत्रः अस्ति द्वितीयो नन्दः नन्दः नाम किं करोति पञ्चास्यात् पञ्चमुखयुक्तात् पितुः शिवात् अधिकः षडाननः जातः स्कन्दः वर्तते एकः पुत्रः कुशलीभनाथ वक्त्रः द्वितीयस्तावत् षडाननः इति हिमाद्रितनयायाः पुत्रद्वयमस्ति इतोपि कामाक्षी विषये वक्तव्यं किमस्ति इति कविः एतावता तत्र कामाक्षी देव्याः वर्णनं कृत्वा समापयति स्वः एकाम्बरेश्वर वर्णनं समापयति धन्योऽस्मि स्वामी धन्योऽस्मि स्वामिन्
தாசன்